दशमस्कन्धः 73rd chapter रागं सारंगा श्रीशुक उवाच अयुते द्वेषतान्यष्टुः लीलयायुधि निर्जिताः ते निर्गता गिरिद्रोण्या मलिना मलवाससः चुक्षामा शुष्कवदनाः संरोध परिघर्षिताः ददृशुस्ते घनश्यामम् पीतकौशेयवाससं श्रीवत्साङ्गं चतुर्बाहुम् पत्तगर्भारुणेक्षणम् चारु प्रसन्नवदनं स्फुरन्मकरकुण्डलम् पद्महस्तं गदा शङ्करदाङ्गैः उपलक्षितम् किरीटहारकटकटिसूत्राङ्गदाचितम् राजत्वरमणिग्रीवम् निवीतम् वनमालया पिबन्त इव चक्षुर्भ्याम् निघन्त इव जिह्वया जिग्रन्त इव नासाभ्याम् रम्भन्त इव बाहुभिः प्रणेमुरहतपाप्मानो मूर्धविपादयोर्हरिः हरेः कृष्णसन्दर्शनाह्लाद दुस्तसंरोदनक्लमाः प्रशंसुहूर्षीकेशम् गीर्भिः प्राञ्जलयो नृपाः राजानौचुः नमस्ते देवदेवेश प्रपन्नार्तिहराव्यय प्रपन्नान् पाहि नः कृष्णा निर्विन्नान् घोरसंश्रितेः नैनं नाथान् वसूयामो मागधम् मधुसूदन अनुगृहो यद्भवतो राज्ञां राजच्युतर्विभो राजैश्वर्यमदोन्नद्दो न श्रेयो इन्दते नृपः तन्माया मोहितो नित्या मन्यते सम्पदोचलाः मृगतृष्णां यथा बाला मन्यन्त उदकाशयन् एवं वैकारिकी मायामयुक्ता वस्तु चक्षते वयं पुरा श्रीमदनष्टदिष्टयो जिगीषयास्य इतरे तरस्पृतः ग्रन्थः प्रजा स्वातिनिर्घृणा प्रभो मृत्युम् पुरस्त्वा विगणय्य दुर्मदाः त एव कृष्णाद्य कबीररं कसा दुरन्तवीर्येण विचालिता स्त्रियः कालेन तन्वा भवतु नुकम्पया विनष्टदर्पाश्चरणो स्मराम ते अतो न राज्यं मृगदृष्टिरूपितं देहेन शश्वत्पततार्जाम्बुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनं तं नः समाविशोपायं येन ते चरणाब्जयोः स्मृतिर्यथा न विरमेत् अपि संसरतामिह कृष्णाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुकोवाच तं स्तूयमानो भगवान् राजभिर्भुक्तबन्धनैः तानाभिकरुणस्तात शरण्यः लक्ष्मया गिरा। श्रीभगवानुवाच अद्य प्रभृतिवो भूपा मय्यात्मनि अखिलेश्वरे सुदृढा जायते भक्तिः बाणमाशंसितं तथा दृष्ट्या व्यवसितं भूप भवन्तर्तवासिनः श्रियैश्वर्यमदोन्नाहं पश्य उन्मादकं नृणाम् ऐहयो नघुशोवेन रावणो नरको परे श्रीमदान्रंशितास्थानात् देवदैत्य नरेश्वराः भवन्त एतद्विज्ञाय देहाद्युत्पाद्यमन्तवत् मां यजन्तोऽध्वरैर्युक्ताः प्रजाधर्मेण रक्षथ सन्तन्मद्धः प्रजातन्तून् सुखं दुःखं भवाभवो प्राप्तं च सेवन्तो मच्चित्ता विचरिष्यथ उदासीनाश्च देहादौ आत्मा रामादृतव्रताः मय्या वेश्यवनस्तम्यङ्ग मामन्ते ब्रह्मयास्यथ। श्रीशुकोवाच इत्यादिश्य नृपान् कृष्णो भगवान् भुवनेश्वरः तेषां नियुक्तपुरुषान् श्रियो मज्जनकर्मणि सपर्यां कारयामास सुखदेवेन भारत नरदेवोचितैर्वस्त्रैः भूषणैः स्रग्विलेपनैः बोधयित्वा वरान्नेन सुस्नातान् समलङ्कृतान् भोगैश्च विविधैर्युक्तान् ताम्बूलाद्यै नृपोचितैः ते पूजिता मुकुन्देन राजानो मृष्टकुण्डलाः विरेजुर्मोचिता क्लेशात् प्रावृडन्ते यथाग्रहाः रतान् तदश्वानारोप्य मणिकाञ्चनभूषितान् प्रीणय्य सूनृतैर्वाक्यैः स्वदेशान् प्रत्ययापयत् त एवं मोचिता कृच्छ्रात् कृष्णेन सुमहात्मना युक्तमेव ध्यायन्तः कृतानि च जगत्पतेः जगदुः प्रकृतभ्यस्ते महापुरुषचेष्टितम्
यथा शासते भगवान् तथा चक्रुरतन्त्रिताः जरासन्दं घातयित्वा भीमसेनेन केशवः पार्थाभ्याम् संयुतः प्रायात सकदेवेन पूजितः गत्वा ते खाण्डवप्रस्थम् शङ्कादद्भुर्जितारयः हर्षयन्तः स्वसुहृदो दुर्हृदां च सुखावहाः तक्षुत्वा प्रीतमनसा इन्द्रप्रस्थनिवासिनः मेनिरेमागतम् शान्तम् राजा चाप्तमनोरथः अभिवन्द्यादराजानम् श्रीभीमार्जुन जनार्दनाः सर्वमाश्रावयान् चक्रुः आत्मना यदनुष्ठितम् निशम्य धर्मराजः तत्केशवानुकम्पितम् आनन्द अश्रुकला मुञ्चन् प्रेम्णा नोवाच किञ्चन श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्ण आगमने सप्ततितमोऽध्यायः। श्री अरये नमः, श्री अरये नमः, श्री अरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।